ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोतयिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यातयिषुः शिवतमा शिवम् बभूवते धनुः शिवासरव्याया तवतया नो रुद्रमृडय याते रुद्रशिवातनोरघोरापापकाशिने तया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसेः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् गुरुमाहि पुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असदो अध्यवोचदधिभक्ता प्रथमो दैव्याभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्थाम्रो अरुणभुतभभ्रुः सुमङ्गलः ते चेमागुम् रुद्रा अभितो दिक्षु सिता सहस्रसो वैशागुम्भेणैमहे असव्योऽवसर्पति नीलग्रे भाविलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सधृष्टा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रमुञ्च धन्वनस्त्वमभयो रात्रियोर्ज्याम् याश्च ते हस्तयिषवः पराता भगवो वप अवतत्य धनुस्त्वगुम् सहस्राक्षस्य ते शुधे विशीर्य शिल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् भूत अनेशन्नः शेषव आभुरस्य निषङ्गदिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय दुष्टवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् नृणक्तो विश्वतः अथो य इषु निस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय विशिमते पथीनाम् पतये नमो नमो बभ्रुषाय व्याधिने नानाम् पतये नमो नमो हरिकेशायोपवीतिरे पुष्टानाम् पतये नमो नमो भवस्य हेचै जगताम् पतये नमो नमो रुद्राय तथा विनेक्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वदानाम् पतये नमो नमः रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पतेनाम् पतये नमो नमः पुत्रभीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्थेनानाम् पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायोनाम् पतये नमो नमो निचेरवे परिचयारण्यानाम् पतये नमो नमः सृकाभिभ्यो जिगागुंसद्भ्यो मुष्णताम् पतये नमो नमोऽसि मद्भ्यो नक्तञ्जरभ्रप्रगृन्तानाम् पतये नमो नमः उष्णेक्षिणे गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमद्भ्यो दन्द्वाभिभ्यश्च वो नमो नम आतन्पानेभ्यः प्रतिददानेभ्यश्च वो नमो नम
आयच्छद्भो विसृजेभ्यश्च वो नमोऽस्यद्भो विद्यद्भ्यश्च वो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमः स्वमद्भ्यो जाग्रद्भ्यश्च वो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविद्यन्तीभ्यश्च वो नमः उगणाभ्यस्तृगुम्भरीभ्यश्च वो नमो वृत्सेभ्यो कृत्सपदिभ्यश्च वो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यः रथपतिभ्यश्च वो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः इषुगुर्भ्यो दन्वगुर्भ्यश्च वो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमः स्वभ्यः स्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च बिभिष्टाय च नमो मेधुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आसवे साजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्रियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः गुर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो मन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुचेनाय च आशुरथाय च नमः सोराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्टवे च प्रमुर्साय च नमो दूताहि च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तेष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च वर्थ्याय नमः काट्याय च नीप्याय च नमः सोज्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च पट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः गीत्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हर ओं हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वथाय च दूरे वथाय च नमो